सततयुग केचापि अक्षरमव्यक्तं केषां केयोगवित्तमाः श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपाससते श्रद्धया परयोपेतास्ते मे युक्ततमामतः ये त्वक्षरं मने देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्त्वम् अचलं ध्रुवम् सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः क्लेशाधिकतरस्तेषाम् अव्यक्ता सप्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्वीरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धात् मृत्युसंसारसागरात् भवामि न चिरात्कर्ता मय्यावेशितचेतसां मय्येव मन आदत्स्वा मयि बुद्धिं निवेशयः निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः अत चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन तत मामिच्छाप्तुं धनञ्जयः अभ्यासेऽपि असमर्थोऽसि मत्कर्मा परमोऽभवत् मदर्थमपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि अत एतदपि असक्तोऽसि कर्तुम् अद्योगमाश्रितः सर्वकर्मफलत्यागस्ततत्कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासाज्ञानज्ञानं विशिष्यते ज्ञानात्कर्मफलत्यागस्त्यागाच्यान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रकर्ण एव च निर्ममो निरहङ्कार समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्माधिगनिश्चयः मय्यर्पितमनो बुद्धिर् यो मद्भक्तस्य मे प्रियः अनपेक्षस्य चिरदक्षा उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तस्य मे प्रियः यो न हृष्यसि न द्वेष्टि न शोषति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्यस मे प्रियः शमशत्रौ च मित्रे च ततामानापमानयो शीतोष्णसुखदुःखेषु शमशङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्मामृतमिदं यथोक्तं परियुपासते श्रद्धधानामत्परमां भक्तास्ते अतीव मे प्रियः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः हरिः ॐ तत्सत् हरे कृष्ण।